नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतं। विषयः अस्ति पुरस्तादपवादाः अनन्तरं विधिं बाधन्ते नोत्तरान् इति परिभाषायाः अध्ययनं जायमानमस्ति। परिभाषायाः अर्थः अस्ति अष्टाध्याय्यां यदि अपवादसूत्रं पूर्वं पठितं वर्तते तर्हि तादृश अपवादसूत्रं स्व अव्यवहितं स्वाव्यवहितं पर सूत्रं सामान्यसूत्रं यदस्ति तत् सूत्रमेव बाधते, न तु व्यवहितं यत् सूत्रम्। अतः साक्षात् अनन्तरं किम् अस्ति इति द्रष्टव्यम्। अपवादसूत्रं पूर्वं पठितं चेत् तस्य साक्षात् अनन्तरम् उत्सर्गसूत्रं किम् अस्ति केवलं तस्य एव बाधकं भवति, न तु अन्येषां। तदर्थम् अस्माभिः अत्र प्रथमतया वृद्धिरेचि इति सूत्रमस्ति, सन्धिसूत्रं। तस्य अपवादसूत्रमस्ति एङ्गि पररूपम्। वृद्धिरेचि इत्यनेन अवर्णात् एचि परे पूर्वपरयोः वृद्धिः एकादेशः। एङ्गिपररूपम् इत्यनेन उपसर्गः वर्तते, अवर्णान्त उपसर्गः, तस्य अनन्तरम् एकारादि ओकारादि धातुरूपी शब्दः अस्ति चेत् तदानीं पूर्वपरयोः पररूपादेशः भवति इति एङ्गिपररूपम् इति अपवादसूत्रमस्ति वृद्धिरेचि इत्यस्य। इदानीम् एङ्गिपररूपम् इत्यस्य अपवादः अस्ति एतेदत् यूट्सु इति सूत्रं। यत्र पररूपादेशः प्राप्तः तत्रापि वृद्धि आदेशः इष्यते यदा अवर्णान्तात् इण् धातुः अथवा एद् धातुः, एजादि इण् धातुः एद् धातुः वर्तते चेत् तदानीं पूर्वपरयोः वृद्धि आदेशः भवति इति अपवादसूत्रमस्ति। तर्हि तादृश अपवादसूत्रं केवलम् एङ्गिपररूपम् इत्यस्य एव बाधकं भवति, न तु ओमाङ्गोश्च इत्यस्य। ओमाङ्गोश्च इत्यनेन अवर्णात् ओम् शब्दे परे आङ् शब्दे च परे पूर्वपरयोः पररूपादेशः इति उक्तं। तर्हि पुनः वृद्धिसन्धिम् अपि बाधित्वा पररूपादेशः भवति वा इति अत्र प्रश्नः अस्ति। एतेदत् यूट्सु इति सूत्रम् उमाङ्गोश्च इत्यस्य बाधकम् अस्ति वा न वा। यदि बाधकम् अस्ति तदानीं वृद्धिरेचि एव भवति, न तु पररूपादेशः। तर्हि अस्माभिः किं दृष्टं, परिभाषायाः बलेन पुरस्तादपवादाः अनन्तरान् विधिं बाधन्ते नोत्तरान् इति परिभाषायाः बलेन एतेदत् यूट्सु इति सूत्रं केवलम् एङ्गिपररूपम् इत्यस्य एव अपवादसूत्रं, न तु ओमाङ्गोश्च इत्यस्य। तर्हि अत्र पृथक्तया बलाबलचिन्तनं वयं कुर्मः चेत् एतेदत् यूट्सु अनन्तरम् ओमाङ्गोश्च अनयोः द्वयोः अपि अन्यत्र लब्धवकाशः वर्तते इति कृत्वा तत्र एतेदत् यूट्सु इति सूत्रम् ओमाङ्गोश्च इत्यस्य अपवादः नास्ति। अनयोः अन्यत्र लब्धवकाशः वर्तते, तर्हि तुल्यबलविरोधः वर्तते। तुल्यबलविरोधे सति तत्र विप्रतिषेधे परं कार्यम् इत्यनेन परसूत्रस्य कार्यं भवति। ओमाङ्गोश्च इति सूत्रं परसूत्रम् इति कृत्वा पररूपादेशः भवति। अतः एतेदत् यूट्सु इति सूत्रम् ओमाङ्गोश्च इत्यस्य अपवादः नास्ति। ओमाङ्गोश्च इति सूत्रमपि एतेदत् यूट्सु इत्यस्य अपवादः नास्ति, यतोहि द्वयोः अपि अन्यत्र लब्धवकाशः अस्ति इति कृत्वा एतेदत् यूट्सु इति सूत्रम् ओमाङ्गोश्च इत्यस्य अपवादः अपि नास्ति। अत्र ओमाङ्गोश्च इति एङ्गिपररूपम् इत्यस्य अपवादः वा इति चेत् तथापि नास्ति, उभयत्र पररूपादेशः एव उच्यते। तर्हि द्वयोः अपि निमित्तं भिन्नमेव वर्तते इति कृत्वा ओमाङ्गोश्च इति एङ्गिपररूपम् इत्यस्य अपवादः अपि नास्ति इति तदस्माभिः दृष्टं। तत्पश्चात् रात्राह्नः पुंसि इत्यपि अस्माभिः दृष्टं। तत्र तत्पुरुषसमासे द्वन्द्वतत्पुरुषसमासे यद् लिङ्गम् उत्तरपदस्य यद् लिङ्गं भवति तद् लिङ्गमेव समस्तपदस्य लिङ्गं भवति इति सामान्यव्यवहारः तत्पुरुषसमासे। परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन पुनः यत्र समाहारः कृतः अस्ति, द्वन्द्वः वा भवतु द्विगुः भवतु, समाहारः अस्ति चेत् तदानीं तादृशसमासः नपुंसकलिङ्गे भवति। तर्हि सनपुंसकम् इति सूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रमस्ति। तदनन्तरं रात्राह्नः पुंसि इत्यनेन रात्र अहन् अनन्तरम् अह इत्येते शब्दाः उत्तरपदे सन्ति चेत् तदानीं समस्तपदं पुल्लिङ्गे एव भवति। तर्हि इदं सूत्रं पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य बाधकसूत्रमस्ति, अपवादसूत्रमस्ति। तर्हि इदानीं
सनपुंसकम् इति यत् सूत्रम् अपवादसूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य, तर्हि सनपुंसकम् इति सूत्रं रात्राह्नः पुंसि इत्यस्यापि अपवादः अस्ति वा इति प्रश्नः जायते। तदानीं किं वदामः, सनपुंसकम् इति सूत्रम् अपवादसूत्रं पूर्वं पठितं वर्तते, तादृशसूत्रं केवलं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्यैव बाधकं भवति, न तु अनन्तरविधिः साक्षात् इत्युक्ते तत्र उत्तरविधिं न बाधते, अनन्तरविधिं बाधते। परवलिङ्गद्वन्द्वतत्पुरुषयोः इति अनन्तरविधिः, रात्राह्नः पुंसि इति उत्तरविधिः इति कृत्वा सनपुंसकम् इति सूत्रं रात्राह्नः पुंसि इति सूत्रं न बाधते इति कृत्वा तर्हि अनयोः कीदृशसम्बन्धः इति चेत् बलाबलचिन्तनं कुर्मः चेत् तदानीं द्वयोः अपि अन्यत्र लब्धवकाशः वर्तते इति अस्माभिः गतवर्गे चर्चितं। तर्हि अन्यत्र लब्धवकाशः अस्ति, तुल्यबलविरोधः वर्तते चेत् तदानीं तुल्यबलविरोधे विप्रतिषेधे परं कार्यमिति परसूत्रस्य कार्यं भवति। तर्हि रात्राह्नः पुंसि इति सूत्रस्य अधिकं बलं वर्तते। अतः यत्र उत्तरपदे रात्रिशब्दः अहन् शब्दः अथवा अह इति शब्दः आदेशानन्तरं वस्तुतः अहनेव शब्दः, तस्य अह इति आदेशः यत्र भवति तादृशं वर्तते चेत् तदानीं समस्तपदं पुल्लिङ्गे एव भवति। पुनः तत्रापि बाधकं वर्तते यत् यत्र संख्यापूर्वकं अस्ति, संख्यापूर्वं रात्रिशब्दः, रात्रिशब्दात् पूर्वं संख्या वर्तते चेत् तदानीं समस्तपदं पुल्लिङ्गे न भवति, परन्तु तत्र नपुंसकलिङ्गे भवति इति पुनः विशेषः वर्तते। इति आहत्य तत्र 4 त्रीणि सूत्राणि, अपि च एकं तु तत्र लिङ्गानुशासनस्य वचनम् अस्ति। संख्यापूर्वं रात्रं क्लीबम् इति लिङ्गानुशासनस्य वचनम् अस्ति। तर्हि तत् सर्वं दृष्टम् अस्माभिः, बलाबलचिन्तनमपि साधितं। तत्र बहूनि उदाहरणानि यानि सन्ति तानि सर्वाणि अपि स्वीकृत्य अस्माभिः परिशीलितं। तर्हि इदानीं किञ्चित् तत्र पठित्वा समापनीयमेव अस्ति। तर्हि इदानीम् उदाहरणस्य अनन्तरं यदा द्वन्द्वतत्पुरुषसमासे उत्तरपदे रात्र अहन् अह इति ततः आरभ्य एकवारं पठामः। तत्र सरला भगिनी पठति वा? आं भगिनि। कोष्टके अनन्तरं यत् अस्ति तत् पठामि। ततः भगिनि, आं सत्यम्। अस्तु। यत्र द्वन्द्व तत्पुरुषसमासे उत्तरपदे रात्र अन अह च भवति तत्र युगपत् पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः रात्रा अन्नाः पुंसि इति एतयोः सूत्रयोः प्रसक्तिः भवति। तर्हि किं सूत्रं कार्यं कुर्यात् इति प्रश्नः उदेति। समाहारद्वन्द्वः वा समाहारद्विगुः चेत् सः नपुंसकम् इति अपवादसूत्रस्य अपि प्रसक्तिः भवति। इदानीं यत् भवती उक्तवती, द्वन्द्वतत्पुरुषसमासे उत्तरपदे यत्र 3 पदानि आगच्छन्ति रात्र न अह, तत्र युगपद् यदि भिन्नसूत्राणि आगच्छन्ति तत्र एकमस्ति पर्वलिङ्गद्वन्द्व तत्पुरुषयोः। अनेन सूत्रेण किं भवति, यत् पदं परम् अस्ति, उत्तरपदे अस्ति, तस्य लिङ्गमेव गृहीतम् इति भवति। यदि द्वन्द्व समासः अस्ति वा तत्पुरुषसमासः, वयं जानीमः द्विगुसमासः अपि तत्पुरुषसमासस्य एक भेदः अस्ति, तस्य अपि अत्र अन्तर्भूतः भवति। रात्रा अन्नः पुंसि इति द्वितीयसूत्रमस्ति, तत् परं सूत्रमस्ति पर्वलिङ्गद्वन्द्व तत्पुरुषयोः। परलिङ्गद्वन्द्वतत्पुरुषयोः तस्य संख्या अस्ति द्वितीयपादस्य द्वितीय अध्यायस्य 4. षड्विंशतिसूत्रं। रात्रा अन्ना पुंसि इति अस्ति द्वितीय अध्यायस्य 4. 29सूत्रम्। अनेन सूत्रेण किं भवति, यत्र रात्र अन्न वा अह इति ये उत्तरपदे सन्ति तत्र पुल्लिङ्ग
पुल्लिङ्गस्य विधानं भवति इति भवति अपवाद पर्वलिङ्गद्वन्द्वपुरुषयोः अपेक्षया रात्र अन्नापुंसि इति अपवाद भवन्ति कारणं कि पर्वलिङ्गद्वन्द्वपुरुषयोः उत्तरपदस्य केवलं लिङ्गं स्वीकरोति किन्तु रात्र अन्नापुंसि ये रात्र अन्न एते त्रीणि पदानि सन्ति तस्य पुल्लिङ्ग एव भवेत् तो इति रात्र अन्न अह इति पदानि कृते इति अपवादः भवति तृतीयसूत्रमस्ति सह नपुंसकम् इति सूत्रं यदि अस्ति यदि समाहारद्वन्द्व भवति वा समाहारद्विगसमासः भवति तत्र समाहारे भवति नपुंसकलिङ्गम् इति सूत्रं भवति पर्वलिङ्गद्वन्द्वपुरुषयोः इत्यस्य अपवादः स नपुंसकम् इति तस्य सूत्रसङ्ख्या अस्ति द्वितीय अध्याये चतुर्थपादे सप्तदश सूत्रम् अस्ति इति तो इति भवति पर्वलिङ्गद्वन्द्वपुरुषयोः अपवादसूत्रं तो यदि अस्माकं अनन्तरं यत् पठामि भगिनि पुरस्तापवादानन्तरं पादन्तेन अस्तु अनेन कथं ये अपवादाः भवन्ति सन्पुंसक पर्वलिङ्गस्य द्वन्द्वपुरुषयोः अपवादः भवति रात्र अन्न पर्वलिङ्ग तत्पुरुषस्य अपवादः भवति सनपुंसक रात्र अन्नपुंसि इत्यस्य अपवादः न भवति इत्यस्य यत् प्रतिपाद्यम् अस्ति अनेन परिभाषा यत् वयम् इदानीम् अहं पठामि अत्र पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति परिभाषा प्रवर्तते अर्थात् पूर्वमेव यः अपवादः अस्ति स अनन्तरस्य विधि बाधते न तु उत्तरस्य अपवादसूत्रं समीपवर्तिन् बाधते सः नपुंसकं द्वितीय अध्याये चतुर्थपादे सप्तदशसूत्रम् इति अपवादसूत्रं पूर्वम् अस्ति अतः तत् समीपवर्तिन् सूत्रं बाधते अत्र समीपवर्तिन् सूत्रम् अस्ति पर्वलिङ्गद्वन्द्वपुरुषयोः इति अस्ति षड्विंशतिसूत्रं समान अध्याये एकवारं समानपदे वदतु भगिनि कृपया अस्तु अतः अस्या परिभाषायाः बलेन स नपुंसकम् इति सूत्रं पर्वलिङ्गद्वन्द्व तत्पुरुषयोः इति परसूत्रेण या पर्वलिङ्गतः विधीयते ताम् अपवादत्वात् बाधते स नपुंसकम् इति सूत्रं रात्र अन्ना पुंसि इति सूत्रस्य अपवादः नास्ति यतोहि तत् समीपवर्तिन् अस्ति रात्र अन्ना पुंसि इति सूत्रेण समीपवर्ती नास्ति समीपवर्ती नास्ति एतावत् पर्यन्तं वदामि तत्र अग्रे पठामि वा सम्पूर्णतया पठित्वा वदतु रात्र अन्नाः पुंसि इति सूत्रेण रात्र अन्नाः अन्तः द्वन्द्व तत्पुरुषः पुल्लिङ्गे भवति रात्र अन्ना अन्तद्वन्द्वपुरुषाः पुंसि पुल्लिङ्गे इति अर्थः रात्र अन्नाः पुंसि इति सूत्रम् अनन्तरत्वात् पर्वलिङ्ग अपवादः अपि परत्वात् समाहार नपुंसकतां बाधते अर्थात् सः नपुंसकम् इति सूत्रमपि बाधते पर्वलिङ्गं द्वन्द्वपुरुषयोः इति पूर्वसूत्रेण या पर्वलिङ्गता विधीयते सा बाधित्वा रात्र अन्हा पुंसि इति अपवादसूत्रेण पुंसित्वं साधु पुंसित्वं विधीयते रात्र अन्ना पुंसि इति अनन्तरविधि समीपवर्तन् बाधते अतः पर्वलिङ्गद्वन्द्वपुरुषयोः इति सूत्रमेव बाधते अनन्तरस्य विधि वा प्रतिषेधो वा इति परिभाषया बलेन रात्र अन्ना पुंसि इति अनन्तरविधि समीपवर्तन्
पर्वलिङ्ग द्वन्द्व तत्पुरुषयोः इति सूत्रम् एव बाधते। अस्मिन् परिच्छेदे वयं पश्यामः परिभाषाद्वयम् अस्ति। एका अस्ति पुरस्तात् अपवादः अनन्तरान् विधीन् बाधन्ते न उत्तरान्, द्वितीया अस्ति अनन्तरस्य विधि वा प्रतिषेध वा इति। प्रथमं यत् पुरस्तात् अपवादः अनन्तरान् विधि बाधन्ते न उत्तरान् इति परिभाषा अनुसारेण पर्वलिङ्ग तत्पुरुषयोः इति यत् उत्सर्गसूत्रम् अस्ति तस्य अपवाद सूत्रमस्ति स नपुंसकम् इति। इत्यस्य अपवाद कथं भवति? पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते। तो पर्वलिङ्ग द्वन्द्वपुरुषयोः अस्य सूत्रस्य कृते स नपुंसकं यत् अपवादसूत्रमस्ति तत् पूर्वसूत्रम् अस्ति। अतः पूर्वसूत्रं सह नपुंसकम् इति अपवादसूत्रं भवति पर्वलिङ्गदन्तपुरुषयोः इति सूत्रस्य कृते। अपि इति समीपवचन सूत्रम् अस्ति। तो अनन्तरान् विधि बाधति। तो सह नपुंसकं यत् सूत्रम् अस्ति तस्य अनन्तरान् विधि अस्ति पर्वलिङ्गद्वन्द्वपुरुषयोः, तत् सूत्रस्य बाधा भवति। किन्तु अनन्तरान् यत् विधि अस्ति उत्तरान् विधि अस्ति तस्य अस्ति रात्रा अनापुंसि, तस्य सह नपुंसकम् इति सूत्रस्य कृते इति साक्षात् समीपं सूत्रं नास्ति। रात्रा अनापुंसि इति अस्ति परसूत्रं पर्वलिङ्गद्वन्द्वपुरुषयोः इति समीपवर्तन सूत्रम् अस्ति। अतः रात्रा अनापुंसि सह नपुंसक सूत्रेण न बाधितम् अस्ति। तो इदानीं यत्र अहं एकम् उदाहरणं स्वीकरोमि। अहोरात्रः इति यदि अहोरात्र वयं स्वीकुर्मः, अन्नः रात्रि इति अन्न च रात्रि च इति भवति इतरेतरद्वन्द्वसमासः। अपि पर्वलिङ्गद्वन्द्वपुरुषयोः अनेन सूत्रेण रात्रि अन्नः रात्र्यो इति भवति। तस्य लिङ्गं भवति पर्वलिङ्गदन्तपुरुषयोः अनेन स्त्रीलिङ्गं भवति, कारणक उत्तरपदं स्त्रीलिङ्गम् अस्ति रात्रिपदं। किन्तु समस्तपदं किं भवति भगिनि? क्षम्यतां, समस्तपदं किम् उक्तवती? रात्र्यौ अहोरात्र्योः खलु? अहोरात्र्यो, अस्तु। तस्य अह भवति, अस्तु। अहोरात्र्यो इति भवति द्वन्द्व इतरेतर अहोरात्र्यौ इति लता नद्यौ इति भवति। द्विवचनम् आगच्छति। अन्न एकं भागमस्ति, रात्रि अन्यत् द्विवचनं भवति। अन्न रात्र्यौ रात्र्यौ इति भवति इतरेतरद्वन्द्वसमासः। विसर्गस्य ओकार भवति। रात्र्यौ तु पर्वलिङ्गद्वन्द्वपुरुषयोः इति सूत्रेण उत्तरपदं रात्रि अस्ति। तो तस्य रात्र्यौ इति भवति स्त्रीलिङ्गे। यदि समाहारद्वन्द्व करोमि तत् भवति अहरात्रौ रात्रः इति। यदि अहरात्र अस्ति तस्य पूर्वं स नपुंसकं यदि वयं कुर्मः तो अहरात्रम् इति भवेत्। क्षम्यता, अहोरात्रम् इति भवेत्, कारणं कि समाहारद्वन्द्वसमासे एकवचनम् आगच्छति। रात्र अपि नपुंसकलिङ्गं भवति। समासान्त यदि वयं विधानं कुर्मः अच् प्रत्यय आगच्छति, तो रात्रम् इति आगच्छति। तो स नपुंसकम् इति अनेन रात्रं भवति, अहोरात्रं भवति। किन्तु तस्य
इति अपवादत्वेन अहोरात्रं भवति किन्तु अन्यसूत्रम् अस्ति रात्रा अन्नः पुंसि अनेन अपि रात्र अन्नः अह इति यदि उत्तरपदे अस्ति तत्र पुल्लिङ्ग भवति तो सः नपुंसकं यत् अस्ति सूत्रं तस्य अपि यत् पुरस्तात् अपवादा अनन्तरान् विधीन् बाधन्ते न उत्तरान् तो तस्य अपेक्षा सः नपुंसकस्य अपेक्षा रात्रा अन्नः पुंसि इति सूत्रम् उत्तर सूत्रं भवति न तु अनन्तरं सूत्रं साक्षात् समीपवर्ती सूत्रं नास्ति तो इदानीं रात्रा अन्नः पुंसि तस्य प्रसक्तिः भवति प्राप्तिः अपि भवति तो इदानीं यत् अहोरात्रम् अस्ति तस्य पुल्लिङ्ग भवति तो अहोरात्रः इति भवति इति अपवादत्वेन क्षम्यताम् इति परिभाषासूत्रेण अनन्तरान् विधि भवति किन्तु अपि द्वितीय भवति परत्वात् यदि द्वयोः युगपत् प्राप्तिः अस्ति सः पुस्तकं रात्रा न पुंसि तत्र परत्वात् अपि विप्रतिषेधे परत्वात् रात्रा न पुंसि बलवत् भवति तो तस्य एव कार्यम् अपि प्रसक्तिः अपि प्राप्तिः भवति तो अहोरात्रः भवति कारण कि अन्यत्र लब्धावकाशः अस्ति तत्र सनपुंसकं तत्रापि अन्यत्र अन्य लब्धावकाशः अस्ति कथं रात्रः यत् अस्ति तत्रापि पूर्वरात्रः इति भवितुं शक्नोति एकदेशी समासे तत्र प्रसक्तिः भवति सः नपुंसकं यद् अस्ति तत्र न केवलं द्विगु समाहारद्वन्द्वपरि समाहारद्विगुसमासे अपि तस्य प्रसक्तिः भवति तो अतः अन्यत्र न तथा नास्ति समाहारे द्विगुः अपि अवकाशः अस्ति इति कृत्वा अन्यत्र लब्धावकाशः नास्ति समाहारद्वन्द्वे अपि अन्यत्र लब्धावकाशः अस्ति खलु इत्युक्ते रात्रिशब्दं विहाय अन्यत्र अवकाशः अस्ति खलु आम् या अन्ये पदानि आगच्छन्ति तस्य अस्तु अस्तु यथा दन्त औष्ठम् इति वयं कुर्मः दन्त औष्ठम् इति अस्ति खलु अस्तु तो इति अभवत् पूर्व पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरात् इदानीं यदि वयं रात्रान्ना पुंसि पर्वलिङ्गदन्तपुरुषौ तयोः मध्ये यदि युगपद् कार्यं भवति तत्र किं सूत्रं स्वीकर्तव्यं तो अत्र भवति अस्माकं अनन्तरान् विधि प्रतिषेधो वा इति परिभाषा सहायेन वयं रात्रा अन्ना पुंसि इति स्वीकुर्मः कारण कि अनन्तरस्य विधि प्रतिषेध पर्वलिङ्ग इति पूर्वसूत्रमस्ति तस्य साक्षात् अनन्तरम् अस्ति पर्वलिङ्ग रात्रा अन्ना पुंसि तस्य बाधा कर्तुं शक्नोति तस्य अपवाद अपि वयं वक्तुं शक्नुमः तो रात्रा अन्ना पुंसि यत्र रात्रि वा अह शब्द परे अस्ति तत्र उत्तरपदस्य न स्वीकृतं केवलं पुल्लिङ्ग आनीतव्यं तो अत्र अहोरात्रः यत्र अस्ति तत्र वयं पुल्लिङ्गपदं स्वीकुर्मः तो अहो रात्रः इति पुल्लिङ्गे भवति अपि अन्यम् अस्ति यदि द्विग समासः अस्ति द्वन्द्व इतरेतर द्वन्द्वः अस्ति चेत् किं भवति इतरेतर द्वन्द्वः तत्र इति भवति न रात्र अन्ना पुंसि तदेव कार्यं करोति इतरेतर रूपं किं भवति अहोरात्रः इति भवति न पुल्लिङ्गे समासः भवति इति समीचीनं परन्तु समस्तपदं किम् इतरेतरे द्वन्द्वे तत्र अहोरात्र्यौ इति पर्वलिङ्गद्वन्द्वपुरुषयोः अनेन भवति रात्रा अन्ना पुंसि रात्र्यौ इति तस्य नपुंसकलिङ्गं द्विवचने करणीयं वा
न नपुंसकलिङ्गं किमर्थं? नो ऐ मीन् पुंसि इति भवेत् रात्रौ इति भवेत् रात्रौ अहोरात्रौ इति भवेत् इति भवेत् रात्रः इति रामवत् इति रात्रौ आगच्छति अहोरात्रौ इति भवेत् समीचीनं सम्यक् भगिनि समीचीनं तर्हि अत्र इदानीं तत्र कोऽपि वदतु सनपुंसकं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादः इति कथम् अपवादः निर्मीयते? निरवकाशम् अपवादस्य लक्षणं वदतु कथं निरवकाशत्वं? उत्सर्गसूत्रं तु परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन यत्र द्वन्द्वसमासः अस्ति तत्पुरुषसमासः अस्ति सर्वेषु द्वन्द्वसमासेषु तत्पुरुषसमासेषु तत्र उत्तरपदं यत् लिङ्गमस्ति तदेव भवति परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति परन्तु तस्य अपवादः भवति सनपुंसकम् इत्यनेन तत्र यदि द्विगुसमासे अपि च द्वन्द्वसमासे समाहारे द्विगु इति कश्चिदेव विभागः तस्मिन् तत्र नपुंसकं भवति इति मत्वा तत्र अस्मिन् सूत्रे सब्सेट् अस्ति सनपुंसकम् इति यदि सूत्रं कार्यं न करोति तत्र सूत्रस्य कार्यं कुत्रापि न भवति परन्तु द्विगु समाहारे द्विगु अपि तत्पुरुषसमासः इति भवति इति कारणात् तत्र एतत् सूत्रम् इति अत्र कार्यं न करोति तर्हि कुत्रापि कार्यं कर्तुं न अर्हति इति कृत्वा अपवादः निर्मितः तादृश अपवादः पूर्वम् उक्तः इति कृत्वा पुरस्ताद् अपवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषया सनपुंसकम् इति सूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादः इति अस्माभिः ज्ञातम् अपि च तत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इति एव समीपवर्ती अस्ति यदा सनपुंसकम् इति अपवादसूत्रस्य आकाङ्क्षा भवति अहं किं सूत्रं बाधयामि इति आकाङ्क्षा भवति तदानीं वर्तिनः सूत्रं समीपवर्तिसूत्रं यदस्ति तस्य एव बाधकं भवति तादृशसूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इति कृत्वा तस्य बाधकं भवति तेन तस्य आकाङ्क्षा सनपुंसकम् इति सूत्रस्य आकाङ्क्षा पूरिता भवति तत्पश्चात् पुनः अन्यस्य सूत्रस्य बाधां न करोति तर्हि इदानीं सनपुंसकम् इति सूत्रं रात्रान्नः पुंसि इत्यस्य बाधकं न भवति यतोहि तत् सूत्रं समीपवर्ती नास्ति रात्रान्नः पुंसि इति सूत्रेण रात्रान्नः अह्नान्तः द्वन्द्वतत्पुरुषः पुल्लिङ्गे भवति इत्युक्ते तत्र रात्रान्नः पुंसि इत्यत्र उत्तरपदं तत्र रात्र इति शब्दः अह्नः इति शब्दः अह इति शब्दः अस्ति चेत् तदानीं पुल्लिङ्गे भवति तर्हि सनपुंसकम् इति रात्रान्नः पुंसि इत्यस्य बाधकं नास्ति तर्हि अनयोः कीदृशसम्बन्धः इति बलाबलचिन्तनं कुर्मः चेत् द्वयोः अपि अन्यत्र लब्धवकाशः अस्ति रात्रान्नः पुंसि इत्यस्य अन्यत्र लब्धवकाशः पूर्वरात्रः इत्यत्र अन्यत्र लब्धवकाशः अस्ति तत्र पूर्वरात्रः इत्यत्र सनपुंसकम् इत्यस्य प्रसङ्गः नास्ति यतोहि समाहार द्वन्द्वः नास्ति अनन्तरं सनपुंसकम् इत्यस्य अन्यत्र लब्धवकाशः यथा दन्तौष्टम् इत्यत्र सनपुंसकम् इत्यस्य अवकाशः अस्ति परन्तु रात्रान्नः पुंसि इत्यस्य अवकाशः नास्ति इति कृत्वा द्वयोः अपि अन्यत्र लब्धवकाशः अस्ति अतः तुल्यबलविरोधः वर्तते इति कृत्वा रात्रान्नः पुंसि इति परसूत्रं तस्य एव प्रसङ्गः भवति यत्र उत्तरपदं रात्रि अह्नः अथवा अह इति शब्दः अस्ति अपि च इदानीं रात्रान्नः पुंसि अपि च सनपुंसकम् अनयोः उत्सर्ग अपवादः इति सम्बन्धः नास्ति इति ज्ञातम् अस्माभिः तर्हि रात्रान्नः पुंसि इति परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रम् अस्ति वा इति वयं पश्यामः चेत् यत्र यत्र रात्रान्नः पुंसि इति सूत्रम् आगच्छति कार्यार्थं तत्पुरुषसमासे तत्र सर्वत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रमपि आयाति इति कृत्वा यदि सर्वत्र परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रमेव कार्यं करोति तर्हि रात्रान्नः पुंसि इति सूत्रं व्यर्थं भवति इति कृत्वा अपवादबलेन रात्रान्नः पुंसि परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रम् इति वक्तुं शक्नुमः अपि च तत्र अनन्तरस्य विधिर्वा प्रतिषेधः वा इति परिभाषया अपि वयं द्रष्टुं शक्नुमः यत् अत्र यत्र उत्तरपदं रात्र अहन् अह्नः अथवा अह इत्येतेषु त्रिषु शब्देषु कश्चन शब्दः वर्तते तत्र तु
परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य प्रसङ्गः वर्तते तर्हि तादृशविधेः अनन्तरं पुनः तस्मिन्नेव प्रसङ्गे अन्यः विधिः अपि विहितः वर्तते रात्राह्नः पुंसि इत्यत्र अतः अनन्तरम् अस्ति विधिः अत्र पुल्लिङ्गे भवति इति यः विधिः अस्ति तादृशविधिः समीपवर्तिनमेव बाधते समीपवर्तिनं पूर्वसूत्रमेव बाधते इति कृत्वा तत्सूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य एव बाधकं भवति न तु सनपुंसकम् इत्यस्य बाधकं न भवति इति कृत्वा अनयोः तादृशसम्बन्धः एव नास्ति उत्सर्गपवादसम्बन्धः नास्ति अस्तु कोऽपि प्रश्नः अस्ति वा इदानीम् अग्रे गच्छामः तत्र इतरेतरद्वन्द्वः अपि च समाहारद्वन्द्वः इति उदाहरणं स्वीकृत्य एकवारं पश्यामः तत्र वंशी भगिनी अग्रे पठति वा तत्र अहश्च रात्रिश्च इति दृष्टं किल तत्र पूर्वमपि अहश्च रात्रिश्च इति इतरेतरद्वन्द्वे परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रेण समासस्य स्त्रीलिङ्गत्वं प्राप्तम् अस्ति तत् बाधित्वा रात्राह्नाः पुंसि इति अपवादसूत्रेण पुंस्त्वं विधीयते अत्र समाहारे नास्ति विसर्गः अस्ति अतः वा अत्र इति अत्र समाहारे नास्ति इत्यतः सः नपुंसकम् इति सूत्रस्य प्रसक्तिः एव नास्ति अस्तु तत्र अहश्च रात्रिश्च इति उदाहरणमस्ति इतरेतरद्वन्द्वसमासः अहोरात्रौ इति भवति इति तत्र इतरेतर अहोरात्रौ इति भवति इति चिन्तयामि समीचीनं वा भगिनि इतरेतरद्वन्द्वसमासः अहोरात्रम् इति भवति तत्र परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति प्रथमम् उत्सर्गसूत्रमस्ति तत्र रात्रिशब्दः तु तत् प्रथमं तु स्त्रीलिङ्गे शब्दः अस्ति परन्तु तत् परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति बाधित्वा तत्र रात्रिशब्दः स्त्रीलिङ्गं भवति प्रथमं तु परवलिङ्गद्वन्द्वतत्पुरुषयोः इति रात्रिशब्दः अस्ति स्त्रीलिङ्गं भवति अन्तिम समासः तत् परन्तु तत् बाधित्वा रात्रिशब्दः उत्तरपदे अस्ति इति कारणात् रात्राह्नः पुंसि इति सूत्रेण तत्र पुंस्त्वं विधीयते अतः अहोरात्रौ इति रूपं भवति समाहारः सनपुंसकं तु समाहारे द्वन्द्वे एव कार्यं करोति इति कारणात् तत्र तस्य प्रसक्तिः एव नास्ति रात्राह्नः पुंसि एव कार्यं कर्तुम् अर्हति इति अस्मिन् उदाहरणे उक्तमस्ति अग्रे पठतु अहश्च रात्रिश्च अनयोः समाहारः इति समाहारद्वन्द्वे अधुना तु पूर्वं तु इतरेतरद्वन्द्वसमासस्य विषयः जातः अधुना तु समाहारद्वन्द्वस्य विषयः समाहारद्वन्द्वे सनपुंसकम् इति अपवादसूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रं बाधित्वा पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति परिभाषायाः बलेन न तु रात्राह्नः पुंसि इति उत्तरसूत्रम् अतः अत्र समासः नपुंसकलिङ्गे स्यात् किन्तु अत्र रात्राह्नः पुंसि इति सूत्रमपि प्राप्तम् अस्ति सनपुंसकं रात्राह्नः पुंसि इति च इति अनयोः द्वयोः अपि अन्यत्र लब्धवकाशः वर्तते इत्यतः विप्रतिषेधे परं कार्यम् इत्यनेन परत्वात् रात्राह्नः पुंसि इति सूत्रेण समासस्य पुंस्त्वं भवति अतः अहोरात्रः इति समासः पुल्लिङ्गे भवति समाहारे द्वन्द्वे रात्राह्नः पुंसि इति अनन्तरविधिः सनपुंसकम् इति सूत्रं न बाधते अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषायाः बलेन यतोहि सनपुंसकम् इति सूत्रं समीपवर्तिनं नास्ति अत्र समीपवर्ति सूत्रं तु परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रमेव इत्यतः तदेव सूत्रं बाधते रात्राह्नः पुंसि इति अनन्तरविधिः रात्राह्नः पुंसि इति परसूत्रम् अस्ति सनपुंसकम् इत्यस्य अपेक्षया इत्यतः समाहारद्वन्द्वे रात्राह्नः पुंसि इति सूत्रमेव प्रवर्तते परत्वात् विप्रतिषेधे परं कार्यम् इत्यस्य आधारेण पूर्वं तु इतरेतरद्वन्द्वसमासस्य विषये तत्र किं भवति इति दृष्टं तत्र सनपुंसकम् इति सूत्रेणेव कार्यं कर्तुं न अर्हति यतोहि तत्र समाहारे
द्वन्द्व द्विगु इत्यस्मिन्नेव कार्यं कर्तुमर्हति अधुना उदाहरणमस्ति समाहारद्वन्द्वे किं भवति समाहारद्वन्द्वे अहश्च रात्रश्च इति उदाहरणमस्ति अस्मिन् उदाहरणे तत्र समाहारे तु तत्र प्रथमं तु परवलिङ्गद्वन्द्वतत्पुरुषयोः इति कार्यं भवति परन्तु तस्य अपवादत्वेन सनपुंसकं सूत्रम् आगच्छति इति सूत्रम् आगत्य तत्र नपुंसकं लिङ्गं प्राप्नोति प्रथमं तु अतः तत्र परन्तु तत्र अहोरात्रः इति यत् अस्ति इति कारणात् रात्रिशब्दः उत्तरपदे अस्ति इति कारणात् रात्राह्नः पुंसि अपि कार्यं कर्तुम् आगच्छति द्वयोः सूत्रयोः मध्ये सनपुंसकं रात्राह्नः पुंसि द्वयोः सूत्रयोः मध्ये कस्य कार्यं भवति इत्येव प्रश्नः अस्ति अत्र किम् अस्ति इत्युक्ते तत्र प्रथमं तु रात्राह्नः सनपुंसकं तु परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य सूत्रस्य अपवादः एव भवति यतोहि अनया परिभाषया पुरस्तादपवादाः अनन्तरान् विधिं बाधन्ते न उत्तरान् इति कारणात् सनपुंसकं केवलं परवलिङ्गद्वन्द्वतत्पुरुषयोः एव अपवादसूत्रमस्ति न तु रात्राह्नः पुंसि अस्तु तर्हि अधुना तु सनपुंसकम् अपि अस्ति रात्राह्नः पुंसि इति द्वयोः सूत्रयोः मध्ये बलाबलचिन्तनं यदि जायमानम् अस्ति तत्र तु प्रथमं तु विप्रतिषेधे परं कार्यम् इति परिभाषा विप्रतिषेधे परं कार्यम् इत्यनेन तत्र परत्वात् रात्राह्नः पुंसि एव कार्यं कर्तुम् आगच्छति अतः तत्र पुंसं विधीयते समासः भवति अहोरात्रः इति पुंलिङ्गे भवति तस्मात् अनन्तरं अधुना तु अनन्तरस्य विधि वा प्रतिषेधे वा इति परिभाषायाः अपि तत्र कार्यं कर्तुम् अर्हति यतोहि तत्र रात्राह्नः पुंसि यदि कार्यं करोति तत्र भगिनी तत्र मम किञ्चित् क्लेशः अस्ति यतोहि तत्र रात्राह्नः पुंसि इत्यनेन पुंस्त्वं भवति परन्तु तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इति अस्य आवश्यकता किमर्थं तत्र पुनः मम संशयः जातः न इदानीं रात्राह्नः पुंसि अनन्तरं सनपुंसकम् इत्यनयोः विषये अस्माभिः चिन्तितं सत्यं विप्रतिषेधे परं कार्यम् इत्यनेन परत्वात् इति चिन्तितं तत् चिन्तितं परन्तु अत्र परिभाषाया बलेन अपि चिन्तनं कर्तुं शक्यते वा इत्युक्ते परिभाषा अपि विप्रतिषेधे परं कार्यम् इत्यस्य विरोधरूपेण नास्ति अनन्तरस्य विधि वा प्रतिषेधः वा इति परिभाषा अपि विप्रतिषेधे परं कार्यम् इति सूत्रस्य विरोधः अत्र न दृश्यते इत्युक्ते तदपि तदेव वदति अनन्तरस्य विधि वा प्रतिषेधः वा इति परिभाषा अपि तदेव वदति यत् रात्राह्नः पुंसि इति सूत्रं केवलं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य एव बाधकम् अस्ति न तु सनपुंसकम् इत्यस्य अस्तु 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 तर्हि तत्र चिन्तनद्वयं भवति तत्तु एकं तु विप्रतिषेधे परं कार्यम् इत्यनेन रात्राह्नः पुंसि इति एव अन्तिमं सूत्रं भवति द्वितीयचिन्तनं भवति तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इत्यनेन रात्राह्नः पुंसि इति तु सूत्रं पूर्ववर्तिनः सूत्रं किमस्ति इत्युक्ते परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्यैव अपवादसूत्रं भवितुं न अपवादः नास्ति किं वदामि भगिनि तत्र अपवादः भवति वा रात्राह्नः न अनन्तरस्य न किम् उक्तवती रात्राह्नः पुंसि इति सूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्येव बाधकसूत्रं भवति इत्यस्य अपवादसूत्रमस्ति वस्तुतः इत्यस्य अपवादसूत्रमस्ति तत्तु बलबलचिन्तनेन अपवादः इति लभ्यते अत्र अनन्तरस्य विधिर्वा प्रतिषेधः वा इत्यनेन अनन्तरविधिः अस्ति रात्राह्नः पुंसि इति विधिः समीपवर्तिनं पूर्वसूत्रमेव बाधते पूर्वसूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इति कृत्वा तस्य एव बाधकं भवति तस्य बाधकं भवति अतः तत्र अस्तु तत्र अस्तु यत् चिन्तनं वयं स्वीकुर्मः तत् अपि समीचीनं यदि विप्रतिषेधेन अपि कार्यम् अन्तिमरूपं प्राप्नुमः नो चेत् तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषया बलेन अपि
तत्र वयम् अन्तिमरूपम् अहोरात्रः इति अन्तिमरूपं प्राप्नुमः, शुद्धं रूपं प्राप्नुमः। इत्युक्ते परिभाषायाः बलेन अन्तिमरूपं न प्राप्नुमः। अत्र परिभाषा किं वदति इति चेत् रात्राह्नः पुंसि इति सूत्रं सनपुंसकम् इति सूत्रस्य बाधकं नास्ति इति उक्तं तावदेव। इत्युक्ते तत् सूत्रं तस्य अपवादः नास्ति इत्यर्थः। तर्हि पुनः अस्माभिः बलाबलचिन्तनं करणीयं, येन वयं चिन्तयामः द्वयोः अन्यत्र लब्धवकाशः अस्ति इति कृत्वा विप्रतिषेधे परं कार्यम् इत्यनेन परकार्यम्। ओहो, अस्तु अस्तु। तर्हि प्रथमं तु अस्तु, प्रथमं यदि अनन्तरस्य विधिर्वा प्रतिषेधो वा स्वीकुर्मः, नो चेत् तत् त्यक्त्वा अपि विप्रतिषेधे परं कार्यम् इत्यनेन कार्यं भवितुमर्हति इति एव तत्र विप्रतिषेधे इत्यनेन भवितुमर्हति। तदानीम् अस्माकं प्रश्नः तु जायते, यथा तत्र अस्माभिः चिन्तितं सनपुंसकम् इति सूत्रं यथा तत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रम् अस्ति, तथा सनपुंसकम् इति सूत्रं रात्रानहः पुंसि इति सूत्रस्य अपवादसूत्रम् अस्ति वा इति संशयः जातः अस्माकम्। अस्तु, एवम् अत्र यथा तत्र किं रात्रानहः पुंसि इति सूत्रं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रम् अस्ति, तथा सनपुंसकम् इत्यस्यापि अपवादः अस्ति वा इति संशयः पुनः जायते इति इदानीं रिवर्स् जायते। प्रथमं तत्र उपरितः अस्माभिः चिन्तनं कृतम्, इदानीं रिवर्स् अधोभागतः चिन्तनं क्रियते, उपरितः उपरि पर्यन्तम्। तर्हि द्वयोः परिभाषयोः तत्र आवश्यकता अस्ति इति, परन्तु आवश्यकता अस्ति भगिनि, द्वयोः परिभाषयोः आवश्यकता अस्ति एव। तत् त्यक्त्वा कार्यं कर्तुं न अर्हति, यतोहि तत्र प्रश्नस्य उत्तरं न भवति, यतोहि तत्र रिवर्स् इति कुर्मः, रात्राः पुंसि इति कस्य अपवादसूत्रमस्ति इति चिन्तनं जायते, तत्र तु क्लेशः भवति एव। परिभाषायाः आश्रयत्वं करणीयमेव तत्र तु। आम्, समीचीनमस्ति। तर्हि अत्र समाहारद्वन्द्वे अहश्च रात्रिश्च इत्यत्र सनपुंसकम् इति सूत्रं प्रसक्तमस्ति, परवलिङ्गद्वन्द्वतत्पुरुषयोः इति अपि प्रसक्तमस्ति, रात्रानहः पुंसि इति सूत्रमपि प्रसक्तं। तत् त्रीणि सूत्राणि प्रसक्तानि। तदानीं तत्र किं सूत्रं कार्यं कुर्यात् इति अस्माकं संशयः जायते। तदानीं वयं चिन्तनं कुर्मः चेत् सनपुंसकम् इति अपवादसूत्रमस्ति, परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादसूत्रं, सनपुंसकम् इति रात्रानहः पुंसि इत्यस्य अपवादः अस्ति वा इति चेत् न, तदर्थं पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्यनेन सनपुंसकम् इति केवलं परवलिङ्गद्वन्द्वपुरुषयोः इत्यस्य एव अपवादः, न तु रात्रानहः पुंसि इति। तर्हि तत्र सनपुंसकं रात्रानहः पुंसि इत्यस्य अपवादः नास्ति चेत् तर्हि अनयोः कीदृशसम्बन्धः वर्तते इति बलाबलचिन्तनं कुर्मः चेत् वयं पश्यामः द्वयोः अन्यत्र लब्धवकाशः वर्तते इति कृत्वा विप्रतिषेधे परं कार्यम् इत्यनेन रात्रानहः पुंसि इति सूत्रं परसूत्रम् इति कृत्वा तस्य एव बलम् अधिकं भवति इति कृत्वा अत्र समाहारद्वन्द्वे रात्रानहः पुंसि इत्यनेन समस्तपदं पुल्लिङ्गे भवति, अतः अहोरात्रः इति समासः सिद्धः भवति समाहारद्वन्द्वे। तर्हि इदानीम् इतोपि अग्रे वयं चिन्तनं कुर्मः चेत् रिवर्स्तः वयं चिन्तनं कुर्मः चेत् तर्हि तत्र रात्रानहः पुंसि इति अनन्तरविधिः अस्ति। अनन्तरविधिः समीपवर्तिनमेव बाधते। अनन्तरविधेः आकाङ्क्षा भवति, अहं कस्य बाधकं भवामि इति आकाङ्क्षा भवति, तदानीं समीपवर्तिनं सूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इति कृत्वा तस्य एव बाधकं भवति, तस्य एव अपवादः भवति रात्रानहः पुंसि। तर्हि रात्रानहः पुंसि सनपुंसकम् इत्यस्य अपवादः अस्ति वा इति चेत् अपवादः नास्ति, यतोहि तत् सूत्रं समीपवर्तिनं नास्ति। तर्हि पुनः बलाबलचिन्तनं कुर्मः चेत् द्वयोः अन्यत्र लब्धवकाशः अस्ति, परत्वात् रात्रानहः पुंसि इत्यस्य एव कार्यं भवति इति अस्माकं निर्णयः जायते। तर्हि इतरेतरद्वन्द्वसमासः अहश्च रात्रिश्च इत्यत्र तु सनपुंसकम् इत्यस्य प्रसक्तिः नास्ति, केवलं परवलिङ्गद्वन्द्वतत्पुरुषयोः रात्रानहः पुंसि इति सूत्रद्वयस्य एव प्रसङ्गः। तत्र रात्रानहः पुंसि इति सूत्रम् अपवादसूत्रमस्ति इति कृत्वा तस्य कार्यं भवति अहोरात्रौ इति समासः। समाहारद्वन्द्वे तु त्रयाणां सूत्राणामपि प्रसङ्गः, परन्तु अन्ततो गत्वा रात्रानहः पुंसि इति सूत्रस्य एव अधिकं बलं भवति इति कृत्वा तस्य एव कार्यं भवति इति तत्र द्वन्द्वसमासस्य प्रसङ्गे।
तर्हि तत्र समाहारद्वन्द्वे इतरेतरद्वन्द्वे द्वयोः तत्र रात्राणः पुंसि इत्येव कार्यं कर्तुम् अर्हति इति एव। आमाम् आमां सत्यम् उभयत्र तदेव कार्यं करोति परन्तु पूर्वशब्दः संख्यावाचकशब्दः अस्ति चेत् तदानीं रात्राणः पुंसि इति सूत्रमपि प्रबाद्य तत्र लिङ्गानुशासनस्य वाक्यम् अस्ति किं संख्यापूर्वं क्लीबम् इति अस्ति खलु वाक्यं संख्यापूर्वं रात्रं क्लीबम् इति तेन वचनेन यदि रात्रिशब्दः उत्तरपदे अस्ति पूर्वशब्दः संख्यावाचकशब्दः तर्हि तदानीं समासः पुल्लिङ्गे न भवति परन्तु नपुंसकलिङ्गे पुनः भवति अतः द्विरात्रं नवरात्रं गणरात्रं त्रिरात्रम् इत्यादयः अस्तु तर्हि अत्र भगिनी तत्र पूर्वस्मिन् उदाहरणे एकः संशयः अस्ति तत्र वृद्धिरेचि एतत्सु एङ्गिपररूपं वृद्धिरेचि इत्यस्य अपवादसूत्रमस्ति एङ्गिपररूपम् एङ्गिपररूपम् इत्यस्य अपवादः एतत्सु तत्रापि पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इत्यपि तत्र वक्तुं शक्नुमः किल तदेव अस्माभिः चर्चितं खलु तदेव अस्माकं प्रथमम् उदाहरणम् आसीत् खलु पुरस्ताद् अपवाद अनन्तरान् विधीन् इत्यस्य प्रथमम् उदाहरणं तदेव उदाहरणम् अस्ति परन्तु तत्र तु किमस्ति इत्युक्ते तत्र वृद्धिरेचि तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इति कार्यं भवति वा तत्र अनन्तरस्य विधिः न इदानीं तत्र पुरस्ताद् अपवाद इत्यस्य विषये प्रश्नः वा अनन्तरस्य विधिर्वा इत्यस्य प्रश्नः वा द्वयोः यत् अस्माभिः अधुना यत् उदाहरणं दृष्टं तस्मिन् किमस्ति तस्मिन् छायायाम् एव तस्यां छायायां इति अवगन्तुं शक्नुमः चेत् तत्र एतत् उत्सु अपि च एङ्गिपररूपम् ओमाङ्गोश्च इति सूत्रत्रयाणां तत्र अनन्तरस्य विधिर्वा प्रतिषेधः तत्र तु स्पष्टमस्ति एतत् तत्र तु पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते न उत्तरान् इति तु भवति परन्तु अनन्तरस्य विधिर्वा प्रतिषेधो वा तत्रापि भवति वा इति चिन्तनम् अधुना अनन्तरस्य विधि इत्युक्ते तत्र समानरीत्या कार्यं भवेत् इत्युक्ते अत्र पश्यतु रात्राणः पुंसि परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रेण तत्पुरुषसमासे किं भवति इति उक्तं समस्तपदस्य लिङ्गं किं भवति इति उक्तं रात्राणः पुंसि इत्यत्रापि तत्पुरुषसमासस्य विषये एव उक्तं यद् पूर्वम् उक्तं तस्य एव सङ्कोचः कृतः अस्ति इत्युक्ते रात्राणः पुंसि इत्यत्र समस्तपदं उत्तरपदम् आश्रित्य न भवति इति वदति इत्युक्ते प्रतिषेधः अपि अस्ति तत्र रात्राणः पुंसि इत्यत्र यद्यपि तत्पुरुषसमासः अस्ति तथापि उत्तरपदं रात्र अन्नः अह अस्ति चेत् तदानीं समस्तपदम् उत्तरपदस्य लिङ्गम् आश्रित्य न भवति इति वदति तत्र सूत्रम् उत्तरपदम् आश्रित्य न भवति परन्तु तत्र विधिः काः विधिः इति चेत् समस्तपदस्य लिङ्गं पुल्लिङ्गे भवति इति तत्र अंशद्वयं वर्तते पूर्वं यदुक्तं तस्य प्रतिषेधः अपि अस्ति अत्र परन्तु पूर्वस्मिन् उदाहरणे तत् नास्ति अस्तु एङ्गिपररूपं भिन्नं कार्यम् इति कृत्वा अनन्तरस्य विधिः यदुक्तं तस्य विषये पुनः विधिः इति नास्ति अत्र तु भिन्नमेव अस्ति सत्यम् अस्तु इति कृत्वा अनन्तरस्य विधिः इति तथा नास्ति अत्र अतः तत्र रात्राणः पुंसि इति विषये वयं चिन्तयामः रात्राणः पुंसि इत्यस्य विषये चिन्तयामः चेत् तदानीम् अस्माभिः अवगम्यते यत् किञ्चित् इतोपि परिशीलनं कुर्मः चेत् अस्माभिः अवगम्यते यत् अत्र प्रतिषेधः अपि वर्तते उत्तरपदस्य लिङ्गम् अनुसृत्य न भवति इति प्रतिषेधः अपि वर्तते तदानीं परन्तु पुंसि एव भवति इति विधानमपि वर्तते खलु इति कृत्वा सम्बन्धितम् अस्ति इति कृत्वा तदर्थमेव उत्सर्ग अपवादः इति अपि आगतं तत्र अस्तु तर्हि इदानीम् अस्माभिः तिस्रः परिभाषाः अधीताः खलु
अनन्तरस्य विधिः वा प्रतिषेधः वा इति एकं, मध्ये अपवादाः पूर्वान् विधीन् बाधन्तेनोत्तरान् इति द्वितीयं, तदनन्तरं पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्तेनोत्तरान् इति तिस्रः परिभाषाः अधीताः। तर्हि इदानीम् अस्माकं प्रकृतविषयः कः? कोऽपि स्मरति वा प्रकृतविषयः कः इति? षष्ठी तत्पुरुषसमासस्य निषेधसूत्राणि। सत्यं तस्मिन् प्रसङ्गे एव एतत् सर्वम् अधीतं। तर्हि अत्र अस्माकं मूलविषयं प्रति गच्छामः, पुनः गच्छामः। अत्र किं वक्तुमिच्छामि चेत् अस्माकम् एकः छात्रः, यं छात्रं वयं सर्वे जानीमः, तस्य नाम अत्र नास्ति, परन्तु तेन अत्र एतद् मानचित्रं कृतमस्ति पुरस्ताद् अपवादाः इत्यस्य विषये। वृद्धिरेचि अपि च किम् एङ्गिपररूपम् एतत् युट्सु एतत् सर्वं स्वीकृत्य सम्यक्तया प्रतिपादितमस्ति एकस्मिन् एव मानचित्रे सर्वं स्थापितमस्ति। अतः एकवारं तत्र श्रीराम महोदय कृपया अस्मान् बोधयतु। न केवलम् अस्य विषये अपि च अत्र अन्यत् रात्रान्नः पुंसि इत्यस्य विषये अपि चित्रं निर्मितमस्ति, तद् वयम् अनन्तरं स्थापयामः। अत्र भवन्तः द्रष्टुं शक्नुवन्ति। अस्तु भगिनि, नमस्कारः। नमस्कारः। अस्तु, अत्र प्रथमम् अस्ति तत्र सर्वेषां सूत्राणां सामान्य उदाहरणं। तत्र कृष्ण ऐकत्वं, कृष्णयोगः ऐकत्वम् इति अस्ति। कृष्ण इत्यत्र अवर्णात् एचि परे पूर्वपरयोः वृद्धि एकादशः भवति। तर्हि कृष्ण इत्यत्र अवर्णान्तः अस्ति। एकत्वम् इत्यत्र एकारः एचि इति प्रत्याहारे अन्तर्भूतः अस्ति इति कृत्वा तत्र वृद्धिः एकादेशः भवति। कृष्णैकत्वम् इति भवति, तत् सामान्यमस्ति। इदानीम् उपयोगः येजते इति उदाहरणमस्ति। अत्र उप इति अवर्णान्तः अस्ति। एजते इत्यत्र एकारः एच् प्रत्याहारे अस्ति, एजादिः अस्ति, एजते। अत्र वृद्धिरेचि इत्यस्य अवकाशः अस्ति, यतोहि अवर्णात् एचि परे पूर्वपरयोः वृद्धिः एकादेशः। तर्हि उपैजते इति स्यात्। अत्र किं जातम् इति चेत् तत्र भिन्नं सूत्रम् अस्ति, तद् अपवादरूपेण प्रवर्तते। एङ्गिपररूपम् इत्यत्र अत्र उपसर्ग, प्रायः उपसर्गात् अवर्णन्तात् उपसर्गात् एङ्गी परे पररूपम् एकादेशः स्यात् इति भवति प्रायः। अत्र उप इति उपसर्गः अस्ति। उपसर्गः उपसर्गः आवश्यकम्। अवर्णन्तात् उपसर्गात्, उपसर्गापि आवश्यकम्। उपसर्गात् ऋति धातोः इत्यस्मात् तत्र अनुवृत्तिः भवति। उपसर्गाणां विषये एव एङ्गिपररूपम्। अत्र उपसर्गः अवर्णान्तः अस्ति। एजते इत्यत्र एकारः एच् एओङ् इत्यत्र एङ् प्रत्याहारे अस्ति इति कृत्वा तत्र एङ्गिपररूपमिति सूत्रं प्रवर्तते। अनेन तत्र पररूप एकादशः भवति। उपेजते इति भवति। एतद् तु वृद्धिरेचेः इति सूत्रस्य अपवादसूत्रमस्ति एङ्गिपररूपम् अस्मिन् सन्दर्भे। इदानीम् उपयोगः एति इति अस्ति। अत्र उप इति उपसर्गः अस्ति। एति इति अत्र एङ् प्रत्याहारे एकारः
प्रथमवर्णः अस्ति एति तत्र एवम् अवर्णन्तात् उपसर्गात् एङ्गि परे अत्र पररूपम् एकादेशः स्यात् यथा पूर्वम् आसीत् अत्र वृद्धिरेचि इत्यस्यापि अवकाशः अस्ति अवर्णात् एचि परे पूर्वपरयोः वृद्धि एकादेशः स्यात् तर्हि अनयोः सूत्रयोः अवकाशः अस्ति अत्र एङ्गि पररूपं वृद्धिरेचि इति सूत्रं सूत्रम् एङ्गिपररूपम् इति सूत्रेण वृद्धिरेचि इति सूत्रं बाधितं भवति तर्हि एङ्गिपररूपम् अत्र प्रवर्तेत अत्र तत् सूत्रं प्रबाद्य एतद् युत्सु इति भिन्नं सूत्रं प्रवर्तते इदं सूत्रं इत्युक्ते अत्र एति एधति ऊटि च परे अत्र अवर्णात् एति एधति ऊटि च परे पूर्वपरयोः वृद्धि एकादेशः पुनः वृद्धि आदेशः भवति अत्र सूत्रक्रमं पश्यामश्चेत् वृद्धिरेचि तदनन्तरम् एतेतद्युत्सु तदनन्तरमेव एङ्गिपररूपम् तर्हि वृद्धिरेचि तस्य अपवादः एङ्गिपररूपं तस्य अपवादः एतेतद्युत्सु तु साक्षात् अनन्तरं वृद्धिरेचि इति सूत्रस्य अनन्तरमेव अस्ति एवमस्ति क्रमः तर्हि उपयोगः एति इत्यत्र यत्र इन् एति एतेतद्युत्सु इत्यत्र इन् धातोः उल्लेखः एति इति शब्देन कृतः अस्ति इत्युक्ते तस्य परामर्शः कृतः अस्ति इति कृत्वा अत्र एति इति रूपं इन् धातोः तत्र इन् धातोः कर्तरि लट् लकारे भवति लट् लकारे भवति इति कृत्वा उपयोगः एति इत्यत्र एतेतद्युत्सु इति सूत्रं प्रवर्तते अनेन उपैति इति भवति तत्र पूर्वरूपं भवति चेत् उपेति इति स्यात् तु तत्प्रभाद्य उपैति इति रूपं भवति अनेन वृद्धिः एव आदिष्टः भवति इदानीम् अत्र चतुर्थं सूत्रम् अस्ति उमङ्गौश्च तस्य कार्यं कथम् इति चिन्तयामः तत्र अद्य योगः आङ् योगः इङ्कति अस्तु तद् इङ्कति इति एव अस्ति क्रियापदम् इङ्कति तर्हि अत्र किम् अस्ति चेत् अत्र आङ् इति उपसर्गः अस्ति तर्हि आयोगः इङ्कति अत्र आद्गुणः इति सूत्रेण गुणादेशः एङ्कति इति भवति इदानीम् अद्ययोगः एङ्कति इति अस्ति इदानीं पश्यामश्चेत् तत्र अस्य सूत्रस्य अवगमनार्थं किम् अपेक्षितम् इति चेत् एकारः दृश्यते एकारः इदानीम् अद्ययोगः एङ्कति इत्यत्र अद्य इत्यत्र अवर्णान्तः अस्ति एङ्कति इत्यत्र एकारः प्रथमवर्णः अस्ति तर्हि वृद्धिरेचि इति सूत्रं प्रवर्तेत अद्यैङ्कति इति स्यात् तु अत्र किं भवति इति चेत् तत्र आङ् इति उपसर्गः अस्ति एङ्कति इत्यत्र आङ् इति उपसर्गः अस्ति इति कृत्वा तत्र अत्रापि अन्तादिवच्च इति सूत्रेण परिभाषासूत्रमस्ति अन्तादिवच्च इति परिभाषासूत्रमस्ति अत्र पूर्वपरयोः इत्यस्मिन् अधिकारे यत् कार्यं यत् रूपं प्राप्नुमः ए इति रूपं प्राप्नुमः तद्
आङ् इत्यस्यापि प्रतिनिधिः भवति, इङ्कति इत्यत्र इकारस्य अपि प्रतिनिधिः भवति। इति कृत्वा अन्तादिवच इति परिभाषाबलेन तत्र ए इत्यस्य आङ्त्वं स्वीकुर्मः। तर्हि ओमाङ्गोश्च इति सूत्रेण किं भवति चेत् अत्र ओम् आङ् अनयोः च तत्र पररूपमेकादेशः स्यात् इति अस्ति। इदानीम् अत्र एतेदत्युत्सु इति प्रसक्तमस्ति वा? एतेदद्युत्सु इति न प्रसक्तमस्ति, यतोहि एङ्कति इत्यत्र इन् धातु नास्ति। इङ्कति इत्यत्र इन् धातु नास्ति। अत्र ओमाङ्गोश्च इत्यत्र ओम् आङ् अनयोः आङ् उपसर्ग आङ् इत्यत्र युक्त पदयोः ग्रहणं। तर्हि अत्र ओमाङ्गोश्च इत्यनेन पररूपं विधीयते। ओमाङ्गोश्च तु एङ्गिपररूपस्य साक्षात् अनन्तरम् अस्ति। वृद्धिरेचि एतेदद्युत्सु एङ्गिपररूपम् ओमाङ्गोश्च इति युगलं द्वयम् अस्ति तत्र। वृद्धिरेचि एतेदद्युत्सु वृद्धिम् आदिशतः, एङ्गिपररूपम् ओमाङ्गोश्च इति सूत्रद्वयं पररूपम् आदिशतः आदिशति, सूत्रद्वयम् आदिशति। तर्हि ओमाङ्गोश्च इति सूत्रेण पररूपं भवति। तर्हि अध्येङ्कति इति रूपं भवति। किमर्थम् एङ्गि पररूपं कार्यं न करोति अत्र? एङ्गि पररूपं किमर्थं न कार्यं करोति? यतोहि अद्य इति उपसर्गः नास्ति। उपसर्गात् अवर्णन्तात् उपसर्गात् एव एङ्गि पररूपं तस्य प्रवृत्ति। अस्तु, एतानि सामान्य उदाहरणानि इदानीम् अस्ति। अस्माकं मूल प्रश्नः अव आङ् इहि इति अस्ति। अव आङ् इहि इति अस्ति। अत्र अव इति लोट्लकारः भवितुमर्हति। अव पालय इत्यर्थः अव योगः आङ् इहि इति अस्ति। तर्हि आग् इहि इति अनयोः तत्र यदा संज्ञं कुर्मः तत्र एहि इति गुणः एहि इति भवति। अत्र प्रथमम् अवयोग एहि इति स्थिते वृद्धि इत्यस्य अवकाशः अस्ति, वृद्धिरेचि इत्यस्य अवकाशः अस्ति। यतोहि अव इति इत्यत्र अवर्णान्तः अस्ति, एहि इत्यत्र एकारः आदिमवर्णः अस्ति। तर्हि अवैः इति स्यात्। तु एतत् सूत्रं प्रबाद्य अत्र प्रायः अव इति लोट्लकारः नास्ति। अव इति उपसर्गः स्वीकर्तव्यम्, उपसर्ग स्वीकरणीयं। तर्हि एङ्गि पररूपम् इत्यस्यापि अवकाशः अस्ति, यतोहि तत्र अव इति अवर्णान्त उपसर्गः अस्ति, तस्मात् परं एङ् प्रत्यारस्थ एकारः प्रथमवर्णः अस्ति एहि इत्यत्र। इति कृत्वा एङ्गि पररूपम् इत्यनेन पररूप एकादेशः स्यात्। एङ्गि पररूपम् इत्यनेन पररूप एकादश अवेहि इति स्यात्। तु तत्सूत्रं प्रबाद्य एतेदत् युत्सु
इति कार्यं करोति वा इति चिन्तनीयम्। इदानीम् अत्र एतेदद्युत्सु तस्य अवकाशः अस्ति, यतोहि एकारः तत्र ईकारस्यापि इन् गतौ इत्यत्र ईकारस्यापि प्रतिनिधिः अस्ति, आङ् उपसर्गस्यापि प्रतिनिधिः अस्ति इति कृत्वा अत्र इन् गतौ इत्यस्य धातुग्रहणं भवितुमर्हति एहि इति शब्देन। इति कृत्वा एतेदद्युत्सु इति सूत्रस्य प्रसक्तिः अस्ति अन्तादिवच्च इति परिभाषया एव। तत्र इन् धातुत्वम् अस्ति एहि इति शब्दस्य। इति कृत्वा अवैः इति स्यात्। अवैः इति भवेत्, यतोहि तत्र इतः परं किमपि न भवितुमर्हति। अवैः इति स्यात् तु इदानीम् ए इत्यस्य आङ्त्वं स्वीकुर्मश्चेत्, इदानीम् इन् धातुत्वम् इन् धातोः रूपं एहि इति स्वीकुर्मश्चेत् एतद्युत्सु इत्यस्य प्रसक्तिः प्राप्तिः इति भवेत्। तु आङ्त्वं स्वीकुर्मश्चेत् किं भवति? आङ्त्वं स्वीकुर्मश्चेत् अवर्णात् आङ् इति उपसर्गयुक्तपदमस्ति चेत् तर्हि ओमाङ्गौश्च इति सूत्रं प्रवर्तेत। इदानीम् एतेदद्युत्सु इत्यनेन वृद्धिः भवति वा अथवा ओमाङ्गोश्च इत्यनेन पररूपं भवति वा इति सन्देहः। किं सूत्रं प्रवर्तते इति। इदानीं तर्हि सूत्रक्रमं पश्यामश्चेत् वृद्धिरेचि एतेदद्युत्सु, तदनन्तरम् एङ्गिपररूपं, तदनन्तरम् ओमाङ्गोश्च। वृद्धिरेचि प्रभाते एङ्गिपररूपम्, एङ्गिपररूपं प्रभाते एतेदद्युत्सु। तर्हि एतेदद्युत्सु वृद्धिरेचि अपि च एङ्गिपररूपम् अनयोः मध्ये अस्ति। तर्हि अपि च ओमाङ्गोश्च कुत्र अस्ति इति चेत् एङ्गिपररूपम् इत्यस्य अनन्तरम् अस्ति, एङ्गिपररूपम् इत्यस्य अनन्तरम् अस्ति। तर्हि वृद्धिरेचि एतेदद्युत्सु एङ्गिपररूपम् ओमाङ्गोश्च इति क्रमः। तर्हि एतेदद्युत्सु पुरस्तात् अपवादाः अनन्तरान् विधीन्नेव बाधन्ते न उत्तरान् इति परिभाषा अस्ति। अत्र अनन्तरविधिः अस्ति एङ्गिपररूपम्, उत्तरविधिः अस्ति ओमाङ्गोश्च। तर्हि एतेदद्युत्सु यदि कार्यं कर्तुम् आगच्छति अपि च ओमाङ्गोश्च इति सूत्रमपि तत्र आगच्छति, तर्हि एङ्गिपररूपं केवलं क्षम्यताम् एतेदद्युत्सु इति सूत्रं यदा आगच्छति अपि च ओमाङ्गोश्च इति सूत्रं यदा आगच्छति, तर्हि एतेदद्युत्सु इति सूत्रं केवलं एङ्गिपररूपम् एव बाधते, न ओमाङ्गोश्च इति सूत्रम् इति परिभाषायाः अर्थः, फलितार्थः अस्ति। तर्हि एषा परिभाषा किं वदति इति चेत् एतेदद्युत्सु ओमाङ्गोश्च इति सूत्रस्य बाधकं नास्ति इत्येव वदति। तर्हि किं सूत्रं प्रवर्तते इति चेत् अत्र उभयोः सूत्रयोः अन्यत्र लब्धावकाशः अस्ति, तद् अस्माभिः पूर्वेषु उदाहरणेषु प्रदर्शितम्। इति कृत्वा तत्र विप्रतिषेधे परं कार्यम् इति सूत्रेण ओमाङ्गोश्च इति सूत्रं बलवत् भवति, तत्सूत्रमेव प्रवर्तते इति निर्णयः। अनेन पररूप एकादेशः भवति, अवेहि इति रूपं सिद्ध्यति। उत्तमं महोदय, सम्यक्तया उक्तम्। अस्माकं सर्वेषां सम्यक्तया बोधः जातः इति चिन्तयामि। आं भगिनि,
आं भगिनि बहु सम्यक् अस्ति धन्यवादः सम्यक् अस्ति बहु सम्यक् अस्ति धन्यवादः तर्हि इदानीं एकः प्रश्नः एकः प्रश्नः सूत्रस्ति एकक्षणम् अस्मिन् चित्रे वा चित्रे केवलं धातुसम्बन्धे अस्ति कोऽपि अन्य गम्भीरविषयः नास्ति परन्तु एति एध एति तो अदादिगणः परन्तु एध धातुः वादिगणः अस्ति तर्हि तत्र एध अनुनासिक अनुदात् अस्ति एध धातुः तर्हि एव आत्मनेपदी भवति केवलं अन्यविषयः नास्ति केवलं तत्र एधवृद्धौ धातुः अस्ति परन्तु एधवृद्धौ धातु एधत् ऊठ सु ऊठ तो कोऽपि एदति एदति एति सूत्रस्य पदच्छेदः एति एदति एति एधति ऊठ सु एधति नास्ति एधते अस्ति अत्र एदति अस्ति न तु एदते अत्र एदति इति स्थिपानिर्देशः सूत्रे इक्ष्टिपौ धातुनिर्देशः इत्यनेन स्थिपानिर्दिष्टः अस्ति धातुः एधति इति क्षम्यतां तर्हि अन्य आधारः परन्तु केवलम् अहं केवलम् एधसम्बन्धे एद् धातुः ते एदेव परन्तु धातुनिर्देशः स्थिपा कृतः अस्ति इति कृत्वा एधति इति धातु एध अस्ति परन्तु धातु समीचीनं तर्हि तत्र परिभाषायाः समाप्तिः जाता तर्हि इदानीम् अस्माकं मूलविषयं प्रति गच्छामः तत्पुरुषसमासस्य सारांशः पुनस्मरणं जायमानमस्ति तत्र षष्ठीतत्पुरुषसमासपर्यन्तम् अस्माभिः प्राप्तं तत्र अस्माकं सूत्रमासीत् अधिकरणवाचिना च तत्रैव एतासां परिभाषाणां चिन्तनं तत्र आरब्धा आसीत् तस्मिन् प्रसङ्गे तर्हि इदानीम् अस्माकम् अधिकः समयः नास्ति 10 निमिषाः सन्ति तर्हि अत्र किं कुर्मः इतः अग्रे गच्छामः वा नो चेत् पुनस्मरणं किञ्चित् कुर्मः वा झटिति पुनस्मरणं कुर्मः इति चिन्तयामि एकवारं इदानीं किं पठिष्यति किं सारांशः आम् इदानीं तदेव परिभाषायाः समाप्तिः जाता तर्हि इदानीम् अस्माकं मूलकरपत्रं तत्पुरुषसमासस्य सारांशः इति तत्र द्वितीयतत्पुरुषसमासस्य विषये कः वक्तुमिच्छति अनिमा भगिनी वदति वा केवलं सूत्रं अधिकं किमपि वक्तव्यमिति नास्ति केवलम् अत्र सूत्राणि सन्ति खलु षड् सूत्राणि सन्ति तादृश तत्र सूत्रस्य अर्थः कः इति तावदेव द्वितीया श्रितातीतपतित गत अत्यस्त प्राप्तापन्नैः इति भवति चेत् एत उक्तं पदमस्ति किल श्रितातीतपतित इति एतानि सप्रत्ययान्तशब्दः तेन सह समासः भवति तत् कृष्णं श्रितः इति अस्ति चेत् कृष्णाश्रितः इति भवति उदाहरणेन कृष्णश्रितः कृष्णम् इति द्वितीयान्तं पदं
तेन सह श्रित इति पदं वा अतीत इति एतानि पदानि एताः पदाः सन्ति चेत् द्वितीया एतानि पदम् एतानि पदानि सन्ति चेत् द्वितीयसमासः भवति इति। अत्रापि अन्यत् अपि वक्तव्यं यत् अत्र एतानि सर्वाणि पदानि कीदृशपदानि? तप्रत्ययान्तपदानि। समस्तपदं तु कर्तारमेव बोधयति। समस्तपदं कर्तारं बोधयति, उत्तमम्। इत्युक्ते तप्रत्ययः कस्मिन् अर्थे? कर्तृर्थे अस्ति। तप्रत्ययः, सत्यं, तप्रत्ययः कर्त्रार्थे सन्ति, तर्हि अत्र कर्तारमेव बोधयति इति कृत्वा कर्ता अत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य कार्यं भवति वा? आम् आम्, श्रितः। कृष्णं श्रिता अस्ति चेत् कृष्णश्रिता इति भवति, कृष्णश्रितम् अस्ति चेत् कृष्णश्रितम् इति भवति। तर्हि परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य कार्यमस्ति अत्र? आम् आम् आम्, परवलिङ्गमेव अस्ति। कृष्णश्रितः इति एकः पुरुषः अस्ति चेत् कृष्णश्रितः इति अस्ति किल, सो समस्तपदमपि पुल्लिङ्गे एव भवति, कृष्णश्रितः इति। न, परन्तु समस्तपदे पुरुषः इति नास्ति खलु। इदानीं कृष्णं श्रुतः, श्रुतः इति पदस्य लिङ्गं किम्? परम् अस्ति श्रुतः पुल्लिङ्गे, अतः समस्तपदं कृष्णश्रितः इति एव भवति परलिङ्गम् अनुसृत्य। न, अत्र वस्तुतः श्रुत इति पदस्य लिङ्गं तु अन्यत् पदम् आश्रित्य अस्ति खलु। श्रुत इति पदस्य स्वतन्त्रतया लिङ्गं नास्ति, इत्युक्ते तत्र विशेष्यस्य यद् लिङ्गं तदेव लिङ्गं भवति खलु। परन्तु यदि समास तस्य कृष्णं श्रितः इत्येव लिखामः किल भगिनि। कृष्णं श्रुतः इति किमर्थं लिखामः इति चेत् अस्माकं वाक्यमस्ति रामः कृष्णं श्रुतः इति वाक्यमस्ति, इति कृत्वा श्रुत इति पदस्य लिङ्गं रामः इति पदम् आश्रित्य अस्ति खलु। इति कृत्वा अत्र साक्षात् उत्तरपदस्य लिङ्गम् आश्रित्य इति नास्ति। अत्र तप्रत्ययान्तशब्दाः विशेषणानि भवन्ति, तदानीं तत्पदं तु अन्यत् पदम् आश्रित्य तस्य लिङ्गमस्ति खलु। आमामाम्, विशेषणपदम् इति एव अस्ति। इति कृत्वा अत्र उत्तरपदस्य लिङ्गं यदस्ति तदेव इति न, अत्र तु अन्यत् पदस्य लिङ्गं यदस्ति तदेव लिङ्गं भवति समस्तपदस्य। अस्तु अस्तु, आम्, सम्यक् अस्ति, तदेव भवति मम विषये। अस्तु, अग्रे द्वितीया तत्पुरुषसमासस्य अपवादः प्राप्तापन्ने च द्वितीयया। अत्र प्राप्तापन् इति पदद्वयम् अस्ति, तत्र समासभेदः अपि भवति। अत्र पूर्वपदं किम्, उत्तरपदं किम्? तत्र षष्टि इति न, अत्र प्राप्तापन्ने इत्यस्य वचनं किं, वचनं किम्? तस्य विषये अहं विस्मृतवती भगिनि। प्राप्तापन्ने इति तत्र किं लिङ्गम्? ऊहां करोतु, लिङ्गं किम्? आपन्ने सप्तमी वा? आपन्ने इति एकवचनम्। आपन्ने इति प्रथमद्विवचनं। प्रथमद्विवचनं खलु। अस्तु, तदपि अस्ति। प्राप्तं च आपन्नं च, प्राप्तापन्ने। कृष्णे कृष्णस्य प्राप्तम् इति तादृशम्। अत्र प्राप्तापन्ने च द्वितीया, प्राप्तापन्ने इति प्रथमद्विवचने अस्ति इति जानीमः। द्वितीयया इत्यस्य का विभक्तिः? तृतीया विभक्तिः। तृतीया विभक्तिः। तर्हि किं पदं पूर्वं भवेत्? प्राप्त, प्राप्तापन्ने इति पदम् एव पूर्वं भवेत् खलु। तर्हि तत्र उदाहरणं किं भवति? अत्र अर्थः कः समाससूत्रस्य? केनापि प्राप्तम् इति।
एकं द्वितीयान्तं पदम् इत्युक्ते एकं द्वितीयान्तपदं स्वीकरोतु एकं प्रथमान्तपदं स्वीकरोतु तावदेव प्राप्त इति पदं तत्र उक्तं खलु प्राप्तः इति उक्तं तर्हि इदानीं द्वितीयान्तपदं यत्किमपि स्वीकरोतु प्राप्ता कृष्णं द्वितीयान्तं तु कृष्णम् अस्ति प्राप्त इति प्रथमा यदि सामान्यवाक्यं वक्तुम् इच्छामः चेत् तत्र कथं वदामः कृष्णं प्राप्तः इति वा आम् कृष्णं प्राप्तः इति अस्ति कृष्णं प्राप्तः कश्चन पुरुषः कश्चन कृष्णं प्राप्तः अस्तु तर्हि इदानीं समस्तपदं किं भवति कृष्णप्राप्तः कृष्णप्राप्तः तत्तु द्वितीयश्रितातीतपतित इत्यनेन भवति प्राप्तकृष्णः हा प्राप्तकृष्णः प्राप्तकृष्णः रामः इति खलु प्राप्तकृष्णः यतोहि प्राप्तपदं पूर्वं भवेत् अस्तु समीचीनम् इति तत्र वस्तुतः द्वितीयश्रितातीतपतितः इत्यनेन एव प्राप्तमस्ति तादृशसमासः परन्तु अत्र विपरीतः अस्ति क्रमः प्राप्त आपन्न इति पदद्वयं पूर्वं भवेत् इति कृत्वा तत्र इत्युक्ते एतादृशसमस्तपदानि अपि सन्ति लोके इति कृत्वा अत्र पुनः सूत्रं रचितम् अनेन प्राप्त आपन्ने च इति तत्र उक्तम् इति कृत्वा अत्र सामान्यद्वितीयपुरुषसमासः अपि भवितुम् अर्हति श्रुतातीतपतित इत्यनेन सूत्रेण अत्र विशिष्टसूत्रेण अपि समासः भवितुम् अर्हति अथवा व्यस्तप्रयोगः अपि शक्यते अस्तु अस्तु धन्यवादः भगिनी इदानीम् अन्य विजया भगिनी वदतु स्वयं तेन सूत्रस्य सूत्रार्थः एतत् अत्र तृतीयविभक्ति एव सूचयति खलु महोदय स्वयं तेन इति स्वयम् इत्युक्ते अत्र स्वयमिति तृतीयान्तं नास्ति अव्ययमस्ति तेन इति तृतीयान्तशब्दं खलु आम् तर्हि सूत्रार्थः कः सूत्रार्थः अत्र किमपि नास्ति अत्र पश्यतु स्वयं तेन इति साक्षात् उक्तं खलु तेन इत्यस्य अर्थः कः तेन इत्यस्य प्रातिपदिकं किम् तर्हि त इति त प्रत्यान्तशब्दः कुत्र भवेत् पूर्वपदे वा उत्तरपदे वा उत्तरपदे एव उत्तरपदे पूर्वपदं किं भवेत् अत्रैव स्वयम् इति अस्ति खलु स्वयमिति पूर्वं पदं भवेत् उत्तरपदं त प्रत्यान्तशब्दः भवेत् तर्हि उदाहरणं किं भवितुमर्हति किमपि त प्रत्यान्तशब्दं स्वीकरोतु रामं रामेण अत्र च प्रत्ययम् अत्र गतः इति अपि स्वीकर्तुं शक्यते खलु रामेण गतः अत्र स्वयमिति पदमपि स्वीकरोतु स्वयं स्वयं गतः एव स्वयं गतः स्वयं गतम् इति भवति तावदेव समीचीनम् अस्तु तर्हि खट्वाक्षेपे इति सूत्रं विनय महोदय वदतु आम् खट्वाक्षेपे यदि अहं स्मरामि तर्हि खट्वा अर्थः अस्ति तर्हि अत्र क्षेप
सम्बन्धे कोऽपि यथा उदाहरणसम्बन्धे यदि खट्वा क्षेपे इत्युक्ते अर्थः कः क्षेपे इत्युक्ते क्षेपे अर्थः अस्ति अहं केवलं न स्मरामि निन्दात्मक क्षम्यतां निन्दात्मकशब्द क्षेपे यदि विद्यार्थी गुरुकुल विद्यालये पठति तर्हि खट्वा क्षेपे निन्दात्मक तर्हि खट्वा गुरुकुले विद्यार्थी खट्वा करोति। उत्तरपदं किं भवेत् अत्र उत्तरपदं पूर्वस्मात् सूत्रात् तेन इति अनुवृत्तम् अस्ति। तेन उत्तरं तेन कथम् आयाति अनुवृत्ति पूर्वस्मात् सूत्रात् तेन इति पदम् अनुवृत्तं भवति इति कृत्वा उत्तरपदं भवति तेन। तो अत्र तो इति शब्द तान्तेन सह क्षेपे गम्यमाने समस्यते अहं पठामि अत्र तेन तु आगच्छति। तो तर्हि प्रश्नः कः भवति यः विद्यार्थी न अत्र अधिकं न वक्तव्यं केवलम् उदाहरणं। खट्वा इति पूर्वपदम् उत्तरपदं तप्रत्ययान्तशब्दः तावदेव। निन्दायां गम्यमानायां गम्यमाने परन्तु खट्वा शब्द प्रथमतः खट्वा शब्द तर्हि विभक्ति कः यदि अत्र खट्वा तेन आधारणस्ति तर्हि तो खट्वा विभक्ति तृतीया अस्ति। खट्वा इति तृतीया नास्ति। कुत्र अस्ति तृतीया? प्रथमा तत्र खट्वा इति शब्दः पश्यतु द्वितीयान्तशब्दः। द्वितीया कट्वा सुप् तेन सुपासः क्षेपे तत्पुरुषसमासः। द्वितीयान्तशब्द खट्वा अस्ति। खट्वारूढः खट्वारूढः कट्वाम् आरूढः यः ब्रह्मचारी आसीत् सः कट्वाम् आरूढः। खट्वाम् आरूढः तर्हि तु द्वितीया भवति खट्वाम् आरूढ। तर्हि अत्र गुरुकुले निन्दात्मक व्यवहारः अस्ति। खट्वामरूढः न अपेक्षितः गुरुकुले। खट्वामरूढः अपेक्षितः गृहस्थाश्रमे परन्तु गुरुकुले नास्ति। सम्यक् समीचीनम्। अस्तु तर्हि अत्र अहं किं वदामि इति चेत् किञ्चित् पुनस्मरणं कृत्वा आगच्छन्तु अग्रिमसप्ताहे। झटिति एकवारं परिशीलयित्वा अग्रे गच्छामः। अत्र अधिकरणवाचिना च इति सूत्रं दृष्टम्। इतोपि 1 2 3 4 5 सूत्राणि सन्ति। 5 सूत्राणि पठित्वा वयं समापयामः। तत्पुरुषसमासः इति विषयं समाप्य कर्मधारयः इति समासं प्रति गच्छामः। तर्हि किञ्चित् पुनस्मरणं कृत्वा आगच्छन्ति चेत् सर्वेषां लाभाय भवति। अस्तु तर्हि अत्र स्थगनं कुर्मः। भगिनी किं पञ्चमसूत्राणि किं के कानि? इदानीम् उक्तं खलु अधिकरणवाचिना च कर्मणि च त्रिचकाभ्यां कर्तरि च नित्यं क्रीडा जीविकयोः ईषदकृता इति सूत्राणि अग्रे वयम् इतः पुनस्मरणं करणीयम्। अन्यानि सूत्राणि सर्वाणि कृतानि तस्य विषये पुनस्मरणं कृत्वा आगच्छन्तु।
भगिनी अहं न आगन्तुं शक्नोमि अस्तु नास्ति चिन्ता भगिनि नास्मि गृहे नास्मि नास्ति चिन्ता अस्तु अन्ये कुर्वन्तु ये आगन्तुं शक्नुवन्ति ते कुर्वन्तु अत्र धन्यवादः महोदय अत्र स्थगनं कुर्मः धन्यवादः भगिनि नमस्कारः धन्यवादः भगिनि धन्यवादः धन्यवादः नमस्कारः